हरि ओम् नमस्कारः मित्राणि सुप्रभातं सुदिनमस्तु हावे नाइस् डे अहमस्मि गणेशः PSS किं यूट्यूब पठितः भवतं भवतीनं च सर्वेषां हार्दं स्वागतं करोमि मित्राणि आगच्छन्तु अद्य वयं CET शिक्षाशास्त्री BEd कृते या पाठ्यखसडा अस्ति तस्य विषये आलोचनां कुर्मः। मया सूचनापूर्वमेव दत्तं 2024 तमवर्षे या पाठ्यखसडा आसीत् प्रवेशिकापरीक्षा कृते सा एव अस्मिन् वर्षे अपि अस्ति। पश्यन्तु सिलेबस् डिटेल्स् शिक्षाशास्त्री BEd ACQ P01 यदा आवेदनं करिष्यन्ति तदानीमेव समये क्वश्चन् तत्रैव सब्जेक्ट् कार्ड् आगमिष्यति ACQ P01 शिक्षाशास्त्री संस्कृत BEd कृते अस्तु ACQ P01 शिक्षाशास्त्री BEd पश्यन्तु डिटेल्स् अस्ति तत्र प्रश्नपत्रे कति प्रश्नाः भविष्यन्ति। देयर विल बी वन क्वेश्चन पेपर एकमेव प्रश्नपत्र आगमिष्यति हाव 75 क्वेश्चन तत्र अन्तर्निहिताः भविष्यन्ति। ऑल क्वेश्चन विल बी बेस्ड सब्जेक्ट स्पेसिफिक नॉलेज तथैव ऑल क्वेश्चन आर कंपल्सरी द क्वेश्चन पेपर विल बी इन संस्कृत संस्कृतेन आगमिष्यति। सर्वे जानन्ति एव CBT मोड मध्ये कंप्यूटर बेस्ड टेस्ट मध्ये एव परीक्षा भविष्यति प्रवेशिका परीक्षा संस्कृत भाषायामेव संस्कृतभाषायामेव प्रश्नपत्र आगमिष्यति। पश्यन्तु सिलेबस् डिटेल शिक्षाशास्त्री BEd ACQ P01 पश्यन्तु प्रश्नपत्रं भागत्रयेण विभाज्यते नाम वर्गत्रयेण विभाज्यते सिलेबस् मध्ये यत् अस्ति एव। आदौ सेक्शन 1 प्रथम वर्गे आगमिष्यति। पश्यन्तु proficiency in Sanskrit language proficiency in Sanskrit language अत्र के विषयाः सन्ति प्रथम वर्गे शब्दरूपाणि धातुरूपाणि संधि समासः समासे के सन्ति अव्ययीभाव तत्पुरुषः द्वन्द्व दिगु कर्मधारयः नञ्च बहुव्रीहि तथैव कारकं कारके कर्तृ कर्मकारकं कारणं संप्रदानम् अपादानम् अधिकरणम् उपपदि विभक्तयः तथैव कृदन्ताः निजन्ताः शनन्ताः तद्धिताः अव्यक्त्यार्थकाः तथैव मतुब् बतुब् स्त्री प्रत्ययाः सन्ति टाप् इप् इस् वाच्यं वाच्ये कर्तृवाच्यं कर्मवाच्यं भाववाच्यं च वर्तनिगीता शुद्धि एतत् सर्वमेव अन्तर्निहिताः सन्ति सन्निहिताः सन्ति सेक्शन 1 मध्ये प्रोफिशिएंसी इन संस्कृत लैंग्वेज। द्वितीय वर्गं पश्यामः सेक्शन 2 संस्कृत लिटरेचर पश्यन्तु अत्र के विषयाः सन्ति वैदिकवाङ्मयं ब्राह्मणानि आरण्यकानि उपनिषदः वेदान्त दर्शनानि पुराणानि पुराणानि रामायणं महाभारतं महाकाव्यानि कविः नाटकं तथैव पश्यन्तु गद्यं पद्यं नाम गद्यकाव्यं पद्यकाव्यं चम्पूकाव्यम् आधुनिकरचनाः रचनाकारश्च आधुनिककवयः विषये तेषां कृतीनां विषये प्रश्नः आगमिष्यति। अस्तु तथैव सेक्शन 3 तृतीय वर्गे आगमिष्यति टीचिंग एप्टीट्यूड शिक्षण अभिरुचि पश्यन्तु अत्र के विषयाः सन्ति शिक्षा उद्देश्यं शिक्षायाः उद्देश्यं का शिक्षा शिक्षकगुणाः शिक्षकस्य के गुणाः सन्ति शिक्षणसिद्धान्ताः अनुशासनं शिक्षण अभिवृत्ति तथैव कक्षा प्रबंधनम शिक्षक भूमिका शिक्षण उद्देश्यानि प्राचीन शिक्षा शिक्षा मनोविज्ञानम शिक्षा इतिहास शिक्षा दर्शनम शिक्षा
समाजशास्त्रं समावेशितशिक्षा तथैव शिक्षानीतयः शिक्षानीतयः के शिक्षानीतयः 1968 1968 1986 तथैव 2020 वर्षत्रयस्य एव शिक्षानीतयः तद्विषये प्रश्नः आगमिष्यति। तर्हि एतदेव अस्ति प्रवेशिकपरीक्षां निमित्तमेव अहं डिस्क्रिप्शन् मध्ये लिङ्क् दास्यामि। अस्माकं टेलिग्राम् चैनल् मध्ये यदि जॉइन कर्तुम् इच्छन्ति चेत् डिस्क्रिप्शन् मध्ये लिङ्क् अस्ति, जॉइन कर्तुं शक्नुवन्ति। वाट्सप् ग्रूप् यदि संस्कृत पठन्ति चेत् संस्कृतपठने रुचिः अस्ति चेत् अस्माकं BSS किञ्चित् वाट्सप् ग्रूप् मध्ये अस्ति, अहं डिस्क्रिप्शन् मध्ये लिङ्क् दास्यामि, भवन्तः तत्र जॉइन कर्तुं शक्नुवन्ति। अस्तु मित्राणि, लाइक कुर्वन्तु वा, किमर्थं लाइक न कुर्वन्ति, शेयर कुर्वन्तु। मनसि या कापि शङ्का भवति कमेंट कुर्वन्तु, यथामति यथाशक्ति समस्यानां समाधानं कर्तुं प्रयत्नं करोमि अहं गणेशरः। अस्तु, धन्यवादः मित्राणि, पुनः मिलामः। जय तु संस्कृतं, जय तु भारतं, वन्दे संस्कृतमातरं, जय जगन्नाथ, जय मातारानी।